उपन्यासस्य विषयः सुगमा ग्रन्थः ग्रन्थस्य नामधेयं सुगमा इति सुगमा इत्युक्ते कोऽर्थः स्त्रीलिङ्गशब्दः सुगमा व्याख्या सुगमः ग्रन्थः सुगमं व्याख्यानम् इति सर्वथा वक्तुं शक्यते तिष्वपि लिङ्गेषु विशेषणानां गतिर्भवति पुल्लिङ्गत्वे सति सुगमः ग्रन्थः स्त्रीलिङ्गत्वे सति सुगमा व्याख्या नपुंसकलिङ्गत्वे सति सुगमं पुस्तकं सुगमं व्याख्यानमिति सुगमा व्याख्या अयं ग्रन्थः व्याख्यारूपः विद्यते परमपूज्यैः श्री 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 सच्चिदानन्देन्द्र स्वामिपादैः रचिता एषा व्याख्या सुगमा इति सुगमा इत्यस्य कोऽर्थः सुगमा शब्दः ज्ञातः सुगमा इत्युक्ते कोऽर्थः इत्युक्ते श्रीजनाः एव लिखन्ति सुलभतया गमयति सुष्ठु गमयति सुखेन गमयति इति सुगमा या व्याख्या यद्व्याख्यानं सुलभतया विषयान् गमयति ग्राहयति सा व्याख्या सुगमा इति यदा व्याख्या इत्युच्यते तदा मूलग्रन्थः कः इति संशयः मनसि जायते शङ्कराचार्यैः भाष्यं लिखितं कस्य भाष्यं भगवद्गीतायाः भाष्यं ब्रह्मसूत्राणां भाष्यम् उपनिषदां भाष्यमिति तथैव व्याख्या इत्युक्ते कस्य उपरि व्याख्या इति पृष्टे शङ्करभगवत्पूज्यपादाचार्यैः रचितस्य शारीरिकमीमांसाभाष्यस्य उपोद्घाततया अथवा अवतरणिकतया पीठिकारूपेण रचितम् एकं भाष्यं विद्यते तस्य भाष्यस्य नामधेयम् अध्यासभाष्यमिति सम्यक् श्रूयतां स्मर्यताञ्च अध्यासभाष्यम् अध्यासभाष्यमिति भगवता शङ्कराचार्येण रचितं भाष्यम् इदं भाष्यं कुत्र विद्यते इति पृष्टे शारीरिकमीमांसा भाष्यस्य प्रारम्भे विद्यते ब्रह्मसूत्रभाष्यं शारीरिकमीमांसाभाष्यं वेदान्तमीमांसाभाष्यम् उत्तरमीमांसाभाष्यम् इति एतानि पदानि पर्यायपदानि प्रप्रथमतः ब्रह्मसूत्राणि केन रचितानि भगवता बादरायणेन आचार्येण सर्वज्ञः भगवान् बादरायणः आचार्यः भगवान् वेदव्यासः प्रप्रथमतः सूत्राणि रचितवान् अस्ति तेषां सूत्राणां नामधेयं शारीरिकमीमांसासूत्राणि अथवा वेदान्तमीमांसासूत्राणि अथवा उत्तरमीमांसासूत्राणि अथवा ब्रह्मसूत्राणि इति नामधेयं तानि सूत्राणि पञ्चाशत् अधिक 500 विद्यन्ते तेषां सूत्राणामुपरि भगवान् शङ्करः सर्वज्ञः साक्षात् परमेश्वरस्य अंशभूतः महात्मा यतिपुङ्गवः स्वीयं भाष्यं रचितवान् अस्ति तस्य भाष्यस्य नामधेयं ब्रह्मसूत्रशाङ्करभाष्यम् अथवा शाङ्करब्रह्मसूत्रमिति नामधेयं तद्भाष्यं प्रसन्नं भवति गम्भीरञ्च भवति भाष्यं प्रसन्नगम्भीरमिति वदन्ति प्रसन्नगम्भीररूपं भाष्यं भगवान् शङ्करः एतेषां सूत्राणामुपरि लिखितवान् अस्ति इदानीं ब्रह्मसूत्रशाङ्करभाष्यस्य उपोद्घाततया प्रारम्भे भगवान् शङ्करः कानिचन वाक्यानि लिखति भगवान् शङ्करः लिखति तेषां वाक्यानां नामधेयम् अध्यासभाष्यमिति अध्यासभाष्यं नाम
भगवता शंकराचार्येण ब्रह्मसूत्र भाष्यस्य उपोद्घाततया रचितो भागायत सम्यज्ञातव्यम्। इदानीं किं नाम अध्यास भाष्यम्? अध्यासस्य स्वरूपम्, अध्यासस्य लक्षणम्, अध्यासस्य पर्याय पदानि, अध्यासस्य कार्यम्, अध्यासस्य मूलम्, अध्यासस्य कृत्यम्, अध्यासस्य फलम्, अध्यास निवृत्तिः, अध्यास निवृत्तये ब्रह्मज्ञानं कथम् अपेक्षते, ब्रह्मज्ञानेन कथम् अध्यासः निवर्त्यते, ब्रह्मज्ञानं केषु ग्रन्थेषु उपदिष्टमस्ति इत्यादीनि अनेकानि विषयाणि इत्यादीन् अनेकान् विषयान् अत्र भगवान् शङ्करः सम्यक्तया उपदिष्टवान् अस्ति। अतः अध्यासभाष्यं नाम अद्वैतवेदान्तसिद्धान्ते अत्यन्तश्रेष्ठो भागः। येन विदुषा, येन साधकेन, येन मुमुक्षुणा अध्यासभाष्यं न पठ्यते सः सम्यक् वेदान्तसिद्धान्तं न जानाति। यः साधकः अद्वैतशाङ्करवेदान्तरहस्यं सम्यको ज्ञातुमिच्छति, सम्यको स्वरूपं ज्ञातुमिच्छति, अवश्यं तेन अध्यासभाष्यम् अध्येतव्यमेव इति अस्मद्गुरूणाम् अभिप्रायः। अध्यासभाष्यस्य स्थानम् अत्यन्तश्रेष्ठमस्ति, श्रेष्ठमस्ति। एतद् दृष्ट्वा अस्मद्गुरवः परमपूज्याः अध्यात्मप्रकाशकार्यालय संस्थास्थापकाः अभिनवशङ्कराः कन्नडशङ्कराः महात्मानः षण्णवतिवयसः ज्ञानवयसः विद्यावयसः बुद्धिवयसः आश्रमवयसः अनुभववयसः महात्मानः श्री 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 सच्चिदानन्देन्द्र सरस्वती स्वामिनः एतस्य अध्यासभाष्यस्य उपरि अध्यासभाष्यस्य रहस्यं ज्ञापयितुं दर्शयितुं एकां व्याख्यां लिखितवन्तः। इयं व्याख्या पञ्चपञ्चाशत् अधिक एकोनविंशतितमे संवत्सरे गुरुचरणैः लिखिता, 1955। तस्मिन् संवत्सरे तदा सद्गुरूणां वयः 75, 75 पञ्चसप्ततितमे वयसि इयं व्याख्या सद्गुरुभिः लिखिता अस्ति। सुगमा इत्युक्ते कोऽर्थः? अध्यासभाष्यस्य अर्थः दुर्गमः, भाषाशैली अत्यन्तक्लिष्टा विद्यते। उदाहरणार्थम् एवं प्रारभन्ते भगवन्तः शङ्कराचार्याः, अध्यासभाष्यस्य प्रारम्भः एवं भवति, युष्मदस्मत्प्रत्ययगोचरयोः विषयविषयिणोः तमः प्रकाशवद्विरुद्धस्वभावयोः इतरेतरभावानुपपत्तौ सिद्धायां तद्धर्माणामपि सुतराम् इतरेतरभावानुपपत्तिरित्यतः अस्मत्प्रत्ययगोचरे विषयिणि चिदात्मके युष्मत्प्रत्ययगोचरस्य विषयस्य तद्धर्माणाञ्च अध्यासः तद्विपर्ययेण विषयिणः तद्धर्माणाञ्च विषये अध्यासः मिथ्येति भवितुं युक्तं। तथापि अन्योन्यस्मिन् अन्योन्यात्मकताम् अन्योन्यधर्मांश्चाध्यस्य इतरेतरा विवेकेन अत्यन्तविमित्तयोः धर्मधर्मिणोः मिथ्याज्ञाननिमित्तः सत्यान्धृते मिथुनीकृत्य अहमिदं ममेदम् इति नैसर्गिकोऽयं लोकव्यवहारः इति प्रप्रथमं वाक्यम्, एकं वाक्यम्। इदम् अध्यासभाष्यस्य स्वरूपम्। अस्मिन् वाक्ये पठिते सति कस्य अर्थः सम्भवति? अर्थबोधो न भवति, न कस्याप्यर्थबोधो भवति। एतत् महद्वाक्यम्
अर्थगर्भितं वाक्यमेतत् अतः श्रीचरणाः सद्गुरवः परमकारुण्यसिन्धवः अध्यासभाष्यं दृष्ट्वा अध्यासभाष्ये अनेके ज्ञातव्याः विषयाः सन्ति अध्यासभाष्ये मुमुक्षूणाम् अनेके विषयाः ज्ञापिताः सन्ति यदि सम्यक् अध्यासभाष्यं ज्ञायते तदा शाङ्कराद्वैतवेदान्तसिद्धान्तस्य रहस्यं ज्ञातं भवति इति मत्वा परमपूज्याः श्री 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 सच्चिदानन्देन्द्र सरस्वती स्वामिनः एकां सुन्दरीं श्रेष्ठां प्रधानभूतां व्याख्यां लिखितवन्तः तस्याः व्याख्यायाः नामधेयं सुगमा यद्यपि अध्यासभाष्यवाक्यानि कठिनानि विद्यन्ते यद्यपि अध्यासभाष्यं क्लिष्टमिव ज्ञायते तत् क्लिष्टं भाष्यम् एषा सुगमा नाम्नि व्याख्या सुलभेन अर्थं गमयति ये सुगमा नाम्नि एतां व्याख्यां सुगमा नाम एतत् व्याख्यानं पठन्ति तेषां मनसि ओहो इदानीं मया अध्यासभाष्यस्य अर्थः सम्यक् ज्ञातः इति वदन्ति तस्मात् हेतोः सुगमा इति श्रीचरणाः स्वव्याख्यायाः नामधेयं कृतवन्तः अस्यां व्याख्यायां किं विद्यते इति पृष्टे अनेके विषयाः सन्ति परमपूज्याः सद्गुरुपुङ्गवाः अस्यां सुगमाख्यायां व्याख्यायाम् अथवा सुगमा नाम्नि अस्मिन् ग्रन्थे अनेकान् विषयान् प्रदर्शितवन्तः सन्ति उदाहरणार्थम् अध्यासस्य स्वरूपं किम् किमर्थं भगवन्तः शङ्कराचार्याः प्रारम्भे सूत्राणां भाष्यं विहाय अध्यासभाष्यं लिखितवन्तः इति स्वयमेव शङ्काम् उत्थाप्य श्रीचरणाः उत्तरं ददति बहुवचनं श्रीचरणाः सद्गुरवः उत्तरं ददति अनेके विद्वांसः अत्र एकं प्रश्नं कुर्वन्ति भगवान् शङ्करः अतिप्रसङ्गी कुत इत्युक्ते किमर्थं भगवान् शङ्करः प्रारम्भे अध्यासभाष्यं लिखितवान् तस्य भाष्यस्य आवश्यकता नासीत् खलु प्रथमं सूत्रं किम् ॐ अथातो ब्रह्म जिज्ञासा इति अतः एतत् प्रथमं सूत्रं स्वीकृत्य अतः ब्रह्मजिज्ञासा इति त्रयाणां पदानां भाष्यं लिखितव्यमासीत् भगवता शङ्करेण तद्विहाय साक्षात् सूत्रस्थपदानां व्याख्यानं भाष्यं विहाय किमर्थं भगवान् शङ्करः सूत्रात् अन्यत् सूत्रात् भिन्नम् अध्यासभाष्यं लिखितवान् इति अनेके विद्वांसाः मन्यन्ते तस्या प्रश्नस्य तस्या संशयस्य अत्र व्याख्यायां श्रीचरणाः सच्चिदानन्देन्द्र सरस्वती स्वामिपादाः लिखन्ति इदानीमहं सुगमग्रन्थे सुगमव्याख्यामेव पठामि लिखन्ति श्रीचरणाः भगवान् पादरायणः प्रारम्भे ॐ नमो ब्रह्मविद्यासम्प्रदायकर्तृभ्यो नमो महद्भ्यो नमो गुरुभ्यः सद्गुरूणां श्री श्री सच्चिदानन्देन्द्र सरस्वती स्वामिपादानां वाक्यानि एतानि भगवान् पादरायणः वेदान्तमीमांसाम् आरभमाणः ब्रह्मविदाप्नोति परम् ब्रह्मविद् ब्रह्मैव भवति इत्यादि श्रुतिसमर्पितं निःश्रेयसप्रयोजनं ब्रह्मज्ञानं सपरिकरं निरूपयन् शास्त्रात् सूत्रयामास अथातो ब्रह्मजिज्ञासा इति सुलभतया अर्थबोधो भवति एतद्वाक्यं सुगमायां विद्यते श्रीचरणानां वाक्यं भगवान् पादरायणाचार्यः
सूत्रकारः प्रारम्भे ओम अतातो ब्रह्मजिज्ञासा इति सूत्रं रचितवान्। किमर्थमिति पृष्टे ब्रह्मविदा प्रोति परमिति तैत्तिरीयश्रुतिः, ब्रह्मविद् ब्रह्मैव भवति इति मुण्डकश्रुतिः, तासु श्रुतिषु यद् ब्रह्मविचारं विद्यते तं समर्पयितुं निःश्रेयसः प्रयोजनं ब्रह्मज्ञानम्। ब्रह्मज्ञानादेव निःश्रेयसं भवति, ब्रह्मज्ञानादेव मोक्षः लभ्यते इति दर्शयितुं शास्त्रादौ वेदान्तमीमांसाशास्त्रप्रारम्भे सूत्रयामास कथम् अतातो ब्रह्मजिज्ञासा इति लिखित्वा परमपूज्याः श्रीचरणाः वदन्ति, अथ साधनचतुष्टयसम्पत्त्यनन्तरम् अतातो ब्रह्मजिज्ञासा इत्यस्य व्याख्यानम्। अतः ब्रह्मज्ञानादेव परमपुरुषार्थप्राप्तिः इति श्रुतिसिद्धत्वात् ब्रह्मणः वक्ष्यमाणलक्षणस्य जिज्ञासा कर्तव्या इति श्रीचरणानां वाक्यम्। अनन्तरं लिखन्ति श्रीचरणाः अत्र किमर्थं भगवान् शङ्करः अध्यासभाष्यं लिखितवान्। अध्यासभाष्यलेखने किं प्रयोजनं, को वा हेतुः, किं वा कारणं, किम् उन्मत्तसदृशाः शङ्कराचार्याः? नैव नैव, शङ्करभगवत्पूज्यपादाचार्याः सर्वज्ञसदृशाः, शङ्करभगवत्पूज्यपादाचार्याः विदितसर्वशास्त्राः, शङ्करभगवत्पूज्यपादाचार्याः साक्षात् परमेश्वरस्य अंशभूताः अवतारपुरुषाः, एते भगवत्पादाः शङ्कराचार्याः किमर्थं? सूत्राणाम् अर्थम् अर्थलेखनं विहाय प्रारम्भे किमर्थम् अध्यासभाष्यं लिखितवन्तः भगवन्तः शङ्कराचार्याः इति प्रश्नम् उत्थाप्य श्रीचरणाः लिखन्ति, ब्रह्मज्ञानेन मोक्षः लभ्यते इति भगवान् सूत्रकारः सूचितवान्। अत्र प्रश्नः, ब्रह्मज्ञानेन किं प्रयोजनम्? अज्ञाननिवृत्तिः, ब्रह्मज्ञाने प्राप्ते सति अविद्यानिवृत्तिर्भवति। अविद्या नाम का? अविद्यायाः स्वरूपं किम्? अविद्या अपि वर्तताम्, ब्रह्मज्ञानमपि वर्तताम्। अविद्या विद्ये उभे अपि स एव वर्तेताम्, वर्तताम् वर्तेताम् वर्तन्तम् इति पृष्टे अत्र परमपूज्याः श्री श्री सच्चिदानन्देन्द्र सरस्वती स्वामिपादाः वदन्ति, तत्तु नैव शक्यते। यत्र विद्या तत्र अविद्या नास्ति, यत्र अविद्या तत्र विद्या नास्ति। कुतः? विद्याविद्ययोः परस्परविरुद्धस्वभावत्वात्, तमः प्रकाशवत् विरुद्धस्वभावयोः इति भगवान् शङ्करः वदति। तर्हि ब्रह्मविद्या प्राप्ता साधनचतुष्टयसम्पन्नेन तत्त्वजिज्ञासुना ब्रह्मविचारे कृते सति ब्रह्मज्ञानं जातम्। अनेन ब्रह्मज्ञानेन जातेन किं वा प्रयोजनमिति पृष्टे अज्ञानहानिर्भवति। प्रकाशे आगते सति किं वा प्रयोजनं? तमो निवृत्ति, तमसः निवृत्तिर्भवति खलु, अन्धकारस्य निवृत्ति। यथा सूर्योदये सति सूर्यप्रकाशे आगते सति अन्धकारः निवर्तते, तथैव ब्रह्मविद्यायां प्राप्तायां सत्यम् अविद्या निवर्तते। भवतु, अविद्या नाम का? कीदृशी अविद्या? अविद्यायाः स्वरूपं किम्? अविद्यायाः लक्षणं किम्? अविद्या कथमस्ति, कथं वा निवर्तते इत्यादीन् अनेकान् प्रश्नान् उत्थाप्य प्रारम्भे अवतरणिकायाम् उपोद्घाते भगवान् शङ्करः अध्यासभाष्यं लिखितवान् इति सुगमव्याख्यायां श्रीचरणाः वदन्ति। अत्र ब्रह्मज्ञानार्थं विचारः करणीयः,
ब्रह्मज्ञान प्राप्त्यर्थम अथा तो ब्रह्म जिज्ञासा इति ब्रह्म विचार कर्तव्यः इति उक्त्या तज्ज्ञानमेव परम पुरुषार्थ प्राप्ति प्रति हेतुत्वेन सूचयन् ब्रह्मज्ञानादेव परम पुरुषार्थः ब्रह्मज्ञानादेव मोक्ष प्राप्ति इति सूचयन् सूत्रकारः स्वात्मभूत ब्रह्म प्राप्तिरेव परम पुरुषार्थः तत्प्राप्तिश्च मिथ्याज्ञान व्यवधान निवरण द्वारा इति अर्थात् सूचयति नाम यदि ब्रह्मज्ञानं प्राप्तं तेन ब्रह्मज्ञानेन निवर्त्यमानस्य अध्यासस्य अज्ञानस्य स्वरूपं किमिति ज्ञातव्यम् अत एव भगवान् शंकरः प्रारंभे अध्यास भाष्यं लिखितवान् इति परम पूज्याः श्री श्री सच्चिदानन्देन्द्र सरस्वती स्वामीपादाः वदन्ति इदानीं अत्र श्रीचरणाः वदन्ति अध्यासो नाम किं भगवन्तः शंकराचार्याः एव वदन्ति अध्यासो नाम अतस्मिन् तद्बुद्धिः अतस्मिन् वस्तुनि तद्बुद्धिः या विद्यते सा एव अविद्या स एव अध्यासः इति वदन्ति अत्र श्रीचरणाः व्याख्यायां वदन्ति चिदात्मा तावत् एकः धर्मी अनात्मा च अपरः तयोः इतरेतर अविवेको नाम इतरस्मात् इतरस्य यः विवेकः एवं स्वभावः चिदात्मा तद्विरुद्धस्वभावश्च अनात्मा इति विविच्य निर्धारणं तदभावः एव अविद्या अविद्या नाम किम् आत्मानात्मनोः स्वरूप अज्ञानमेव अविद्या अयम् आत्मा चिदात्मा अयम् अनात्मा अचिदात्मा आत्मा तु सच्चिदानन्दस्वरूपः अनात्मस्तु अनात्मा तु अनात्मास्तु विषयभूतः अनात्मा तु केवलं जनात्मकः देहादिः देहः अनात्मभूतः आत्मा चैतन्यभूतः इति निश्चयज्ञानमेव ज्ञानं यदा एतादृशं निश्चयज्ञानं नास्ति तस्य नामधेयम् अज्ञानमिति अज्ञानेन किं भवति मिथ्याज्ञानं भवति यदा द्वयोः वस्तुनोः द्वयोः पदार्थयोः सम्यक् ज्ञानं न भवति तदा एकं पदार्थम् अन्यथा मन्यते उदाहरणार्थं रज्जुसर्पदृष्टान्तः सायङ्कालसमये मार्गे गच्छन्नस्ति एकः पान्थः गमनसमये सः सर्पं दृष्टवान् सर्पः सर्पः इति भ्रान्तः कुतः सर्पः इति मन्यते इति चेत् तत्र विद्यमानां पारमार्थिकीं रज्जुम् अजानन् सर्पः इति मन्यते यदा समीपं गत्वा पश्यति ओहो इयं रज्जुः इयं पुष्पमाला इति सम्यक् ज्ञाते सति सर्पभ्रान्तिः स्वयमेव निवर्तते तथैव यदा आत्मानात्मविवेकः सञ्जायते आत्मा नाम प्रत्यगात्मभूतः आत्मा नाम साक्षिभूतः आत्मा नाम सच्चिदानन्दस्वरूपः आत्मा नाम कूटस्थनित्यस्वरूपः इति यदा ज्ञायते तदा देहादिषु अनात्मसु अहमिति अध्यासः नैव भवति इति वदन्ति अनन्तरम् अध्यासस्य अनेकानि पर्यायपदानि वर्तन्ते इति श्रीचरणाः वदन्ति अत्रैव भगवान् शङ्करोऽपि वदति तमेतम् एवं लक्षणमध्यासं पण्डिताः अविद्या इति मन्यन्ते अध्यासः अविद्या अज्ञानं ज्ञानाभावः इति एतानि सर्वाणि पदानि पर्यायपदानि भवन्ति अविद्यया एव अज्ञानेनैव अध्यासेनैव बन्धः
अध्यासेनैव सुखदुःखे अध्यासेनैव संसारः भवति अध्यासे निवृत्ते सति अविद्यायां निवृत्तायां सत्यां स्वयमेव आत्मा प्रकाशते सच्चिदानन्दस्वरूपः अहमिति सम्यक् ज्ञायते भवतु कथम् एषः अध्यासः कथम् एषा अविद्या निवर्तते इति पृष्टे विद्यया अत्र भगवान् शङ्करः वदति तद्विवेकेन च वस्तुस्वरूपावधारणं विद्यामाहुः विद्या नाम आत्मनः याथात्म्यज्ञानम् आत्मा यथा विद्यते तथैव ज्ञानं विद्या विवेकः ज्ञानं सम्यज्ज्ञानं सम्यक् प्रत्ययः इति वदन्ति अत्र भगवन्तः पूज्यपादाः सच्चिदानन्देन्द्र सरस्वती स्वामिपादाः सुगमव्याख्यायां वदन्ति अविद्यायाः सकाशात् विवेको नाम तद्वैपरीत्येन विभज्य ज्ञानम् को नाम विवेकः विद्याविद्ययोः विवेकः आत्मानात्मनोः विवेकः ज्ञानाज्ञानयोः विवेकः आत्मा तथैव सत्यमिथ्ययोः विवेकः विवेको नाम कोऽर्थः इति पृष्टे श्रीचरणाः व्याख्यायां लिखन्ति अविद्याया सकाशात् विवेको नाम तद्वैपरीत्येन विभज्य ज्ञानम् अयम् आत्मा अयम् अनात्मा अनात्मा नाम नाहम् आत्मा नाम अहम् कुतः अनात्मभूतः पदार्थः नाहमिति पृष्टे दृश्यत्वात् विषयत्वात् विकारित्वाच्च देहादिः अनात्मभूतः प्रत्यगात्मा आत्मभूतः इति प्रत्यगात्मसकाशात् देहादीनां विभज्य ज्ञानं यति स एव विवेकः इति तस्याः अविद्यायाः विवेकः नेदं सम्यज्ञानमिति विवेचनम् इदानीं देहादिषु अनात्मसु अहमिति या बुद्धिर्विद्यते यत् ज्ञानमस्ति एतत् न सम्यज्ञानम् किन्तु मिथ्याज्ञानम् इति ज्ञातव्यम् इदं मिथ्याज्ञानं कथं वा निवर्तते केन वा निवर्त्यते इति पृष्टे विद्यया ब्रह्मविद्यया आत्मविद्यया एव एतत् मिथ्याज्ञानं निवर्त्यते नान्येन लिखन्ति श्रीचरणः इदं सत्यम् इदं मिथ्या अयमात्मा अयमात्मा अयमनात्मा इति विवेकाभावादेव एतयोः परस्परात्मतया परस्परधर्मवत्त्वञ्च प्रतीयते इति निश्चयं विद्यामाहो श्रीचरणानां व्याख्यानम् अत्यन्तसुन्दरं विद्यते इदं सत्यम् इदम् आत्मतत्त्वं सत्यम् इदं मिथ्या देहादिः मिथ्याभूतः अयम् आत्मा अहम् आत्मा अयमनात्मा इति विवेकाभावादेव हेतोः परस्परात्मतया परस्परधर्मवत्त्वञ्च प्रतीयते कुतः सर्वेऽपि जनाः अनात्मभूतं शरीरम् अहमिति मन्यन्ते अहं सुब्रायशर्मा अहं लक्ष्मीदेवी अहम् अस्य पुत्रः अहमस्य माता इति किमर्थं जानन्ति इति पृष्टे विद्या अभावात् विवेक अभावात् विवेक अभावः एव मिथ्याज्ञानस्य हेतुः यत्र यत्र द्वयोः पदार्थयोः विवेकः नास्ति तत्र अध्यासो भवति इति परमपूज्याः श्रीचरणाः वदन्ति अत एव भगवान् शङ्करः प्रारम्भे अध्यासभाष्यं लिखितवान् अनन्तरं श्रीचरणः अत्र पीठिकाभागे वदन्ति प्रास्ताविकमिति तत्र श्रीचरणानां वाक्यान्येव पठामि सद्गुरुपुङ्गवाः श्रीचरणाः न केवलं श्रोत्रियाः ब्रह्मनिष्ठाः न केवलं पण्डितोत्तमाः किन्तु सर्वज्ञसदृशास्ते
సంస్కృత సాహిత్య సంస్కృత పాండిత్య విషయే తే సిద్ధాస్తా యథా విదుషాం మనసి అపి గ్రంథావలోకనేన అర్థబోధో భవేత్ తథా అత్యంత సుసంస్కృత క్లిష్టాయాం భాషాయాం వ్యాఖ్యానం కృతవంత. ఇదానీం గురువణా వాక్యమేవ పఠామి. కథం గురవః లిఖంతి ఇతి జ్ఞాయతే. ప్రాస్తావికం ప్రారంభే విద్యతే. నిశ్చప్రజమిదం నిశ్చప్రజమిదం వేదాంత సిద్ధాంత నిష్ణాతానాం మహాత్మనాం యత్ జాగ్రత్స్వపి అన్వర్థ జగద్గురు శ్రీ శంకర భగవత్పాదానుగృహీతేషు ప్రస్థానత్రయ భాష్యేషు సర్వ వేదాంత తాత్పర్య నిర్ణాయకత్వేన ముముక్షు మనశ్చకోర చంద్రికాయమానేషు ప్రసన్న గంభీరాయాం తదుపదేశ గంగాయాం. తెలుస్తా ఇల్వా? ಕೇಳ್ತಾ ಇದೆ. ತದುಪದೇಶ ಗಂಗಾಯಾಂ ಪೂರ್ಣಾಮಗಾಹಂ ಅಲಭಮಾನೈಹಿ ಕೈಶ್ಚಿತ್ ಕಾಪಿಲ ಕಾನಾದ ಪಾತಂಜಲ ಆದಿ ತಂತ್ರಾಂತರೀಯ ದರ್ಶನ ಸಂಕಲೀಕರಣ ಮಲೀಮಸಚಿತ್ತೈ ಅನ್ಯಥಾ అన్యథా వ్యాఖ్యాన జాలిత చిత్తత్వా కాంతి శీకతాం ప్రాప్తాః మోముష్యంతే వేదాంత భూత్సవః ఇతి తామేతాం జిజ్ఞాసు చిత్త దురవస్థాం ఆలక్ష్య అహం వివేకతః భాష్యకార ఆశయ నిర్ధారణార్థం సర్వభాష్య దుర్గ ప్రవేశ మర్మస్థానీయ శారీరక మీమాంస భాషోపోద్ఘాత గ్రంథ గ్రంథి భేద క్షమాం సుగమాం నామ్నీం వ్యాఖ్యాం కతిపయాయనేభ్య ఇది లిఖంతి. ఏతేషు వాక్యేషు పఠితేషు పరమ పూజ్యానాం శ్రీ శ్రీ సచ్చిదానందేంద్ర సరస్వతి స్వామి పాదానాం అభిప్రాయ సమ్యగ్ జ్ఞాయతే. తథా చ కేళస్తయ్యా సరి ఏతాని వాక్యాని సచ్చిదానందేంద్ర సద్గురు పుంగమై లిఖితాని సంతి అత్యంత క్లిష్టాని విద్యంతే. అయం గ్రంథ సుగమాఖ్యః గ్రంథ న కేవలం వ్యాఖ్యాన రూపః కింతు సంశోధనాత్మక గ్రంథ. అధ్యాస భాష్యస్య ఉపరి కే విద్వాంసః వ్యాఖ్యానం కృతవంతః తే కుత్ర కుత్ర భాష్యస్య తాత్పర్యం అన్యథా ఉక్తవంతః ఇతి సర్వం విషయం దర్శితవంతః పరమపూజ్యాః శ్రీచరణాః. అనంతరం అత్ర వదంతి భగవద్భాష్యకార అభిమత వేదాంత ప్రక్రియాయాః కేంద్రభూతోపదేశోయం. భగవత్పాదైః శంకరాచార్యైః యత్ అద్వైత సిద్ధాంతం ఉపదిష్టం తస్య అద్వైత సిద్ధాంతస్య కేంద్రభూతః అయం ఉపదేశః. కిం తత్ ఇతి పృష్టే ఇదం వాక్యం సద్గురుణాం వాక్యం. ప్రత్యస్తమిత అశేష విశేషం అవాంగ్మనస గోచరం విశ్వస్య ఆత్మభూతం ఏకమేవాద్వితీయం స్వయం ప్రకాశం వస్తు పరమార్థ సత్యం తస్మిన్ ప్రమాతృ ప్రమాణ ప్రమేయ విభక్తోయం ప్రపంచ అవిద్యా పరికల్పితః ఇతి. అవిద్యయా ఏవ భేదదృష్టిః అవిద్యయా ఏవ జీవ పరమాత్మ ద్వైత జ్ఞానం అవిద్యయా ఏవ పరస్మిన్ బ్రహ్మణి ప్రపంచ దర్శనం పరమార్థతస్తు ఏక దైవానుద్రష్టవ్యం నేహ నానాస్తి కించన ఇతి
ಪರಮಾರ್ಥತಃ ಏಕಮೇವಾ ದ್ವಿತೀಯಂ ಬ್ರಹ್ಮ ಇತ್ಯೇವ ಸತ್ಯಂ ಅಪಿತೋ ಅವಿದ್ಯಯ ತಸ್ಮಿನ್ ಬ್ರಹ್ಮಣಿ ಅಜ್ಞಾನಿಭಿಃ ಅನೇಕೇ ಧರ್ಮಾಃ ಕಲ್ಪಿತಾಃ ಸಂತಿ. ಭವತು ಅವಿದ್ಯಾ ನಾಮಕ ಕೀದೃಶಿ ಅವಿದ್ಯಾ ಅವಿದ್ಯಾಯಾಃ ಸ್ವರೂಪಂ ಕಿಂ ಇತಿ ಪೃಷ್ಟೇ ಸಾ ಇಯಂ ಅವಿದ್ಯಾ ಅಧ್ಯಾಸ ಲಕ್ಷಣ. ಅವಿದ್ಯಾ ನಾಮ ಅಧ್ಯಾಸ, ಅಧ್ಯಾಸ ಏವ ಅವಿದ್ಯಾ, ಅವಿದ್ಯಾ ಏವ ಅಜ್ಞಾನಂ. ವೃಷಾರೂಪಸ್ಯ ಅನಾತ್ಮನಃ ದೇಹ ಕರಣ ಸಂಘಾತ ಲಕ್ಷಣಸ್ಯ ಅಹಂತ ಮಮತ ಅಭಿಮಾನ ಗೋಚರತ್ವಂ ಅಪಾದ್ಯ ಅಸಂಗೇ ಅಪಿ ಪರಮಾತ್ಮನಿ ಮಿಥ್ಯಾ ಪ್ರಮಾತೃತಾಂ ಕಥಯಂತಿ ತಯೋಃ ಆತ್ಮನಾತ್ಮನೋಃ ಇತರೇತರತ್ವ ಇತರೇತರ ಧರ್ಮವತ್ವ ಅಧ್ಯವಸಾನಾತ್ಮಕ ಮಿಥ್ಯಾಜ್ಞಾನ ಮಾತ್ರ ವಿಗ್ರಹ ಸಚಿ ಕಥಂ ನಿಗಂತಿ ಶ್ರೀಚರಣ. ವಾಕ್ಯಾನಿ ಸುಂದರಾಣಿ ವಿದ್ಯಂತೆ, ವಾಕ್ಯಾನಿ ಬಂಧುರಾಣಿ ವಿದ್ಯಂತೆ, ಶ್ರೀಚರಣಾನ ವಾಕ್ಯಾನಿ ಅತ್ಯಂತ ಪ್ರಸನ್ನಾನಿ ವಿದ್ಯಂತೆ. ಅಧ್ಯಾಸೇನ ಅಥವಾ ಅವಿದ್ಯಯಾ ಏವ ಪರಸ್ಮಿನ್ ಪರಮಾರ್ಥಭೂತೆ ಬ್ರಹ್ಮಣಿ ದ್ವೈತ ಪ್ರಪಂಚ ಭಾವನ. ಇದಾನಿ ವಯಂ ಸರ್ವೇ ಪ್ರಪಂಚಂ ಪಶ್ಯಾಮಃ, ಪ್ರಪಂಚ ಸತ್ಯಭೂತ ಇತಿ ವಯಂ ವದಾಮಃ. ಕಿಂ ಪ್ರಪಂಚ ಪರಮಾರ್ಥತಃ ಬ್ರಹ್ಮ ಭಿನ್ನತಯಾ ವಿದ್ಯತೆ ನೈವ ಏಕಮೇವಾ ದ್ವಿತೀಯಂ ಬ್ರಹ್ಮ ಇತಿ ಉಪನಿಷತ್ ವದತಿ. ಬ್ರಹ್ಮೈವೇದಮೃತಂ ಪುರಸ್ತಾತ್ ಬ್ರಹ್ಮ ಪಶ್ಚಾತ್ ಬ್ರಹ್ಮ ದಕ್ಷಿಣ ತಶ್ಚೋತ್ತರೇಣ ಅಧಶ್ಚೋರ್ಧ್ವಂಚ ಪ್ರಸತಂ ಬ್ರಹ್ಮೈವೇದಂ ವಿಶ್ವಮಿದಂ ವರಿಷ್ಠಂ ಇತಿ ಸಿದ್ಧಾಂತ. ಸರ್ವಂ ಬ್ರಹ್ಮೈವ ಅಂತಃ ಬ್ರಹ್ಮೈವ ಬಹಿಃ ಬ್ರಹ್ಮೈವ ದಕ್ಷಿಣತಃ ಬ್ರಹ್ಮೈವ ವಾಮತಃ ಬ್ರಹ್ಮೈವ ಅಧಸ್ತಾತ್ ಬ್ರಹ್ಮೈವ ಉಪರಿ ಬ್ರಹ್ಮೈವ. ವೇದಾಂತ ಸಂದೇಶಾನುಸಾರೇಣ ಇದಂ ಸರ್ವಂ ಹಿ ಬ್ರಹ್ಮಸ್ವರೂಪಮೇವ. ಅಪಿತೋ ಅಸ್ಮಾಕಂ ಕಥಂ ಜ್ಞಾಯ ಕಥಂ ದಿಶ್ಯತೆ ಅಹಂ ಸಂಸಾರಿ ಅಯಂ ಪ್ರಪಂಚ ಸತ್ಯಭೂತ ಪರಮಾತ್ಮ ಭಿನ್ನ ಪರಮಾತ್ಮ ಮತ್ತ ಅನ್ಯ ಪರಮಾತ್ಮ ಸರ್ವಜ್ಞ ಸರ್ವಶಕ್ತ ಅಹಂ ಅಲ್ಪಜ್ಞ ಅಹಂ ಸಂಸಾರಿ ಅಹಂ ಜಾತ ಅಹಂ ಮರ್ತ್ಯ ಇತ್ಯೇವ ಸರ್ವೋ ಜಂತು ಮನ್ಯತೆ. ಅಸ್ಯೈವ ನಾಮಧೇಯಂ ಅಜ್ಞಾನಮಿತಿ. ಅಸ್ಯ ಅಜ್ಞಾನಸ್ಯ ಸ್ವರೂಪಂ ಕಿಮಿತಿ ಪೃಷ್ಟೇ ವಿವೇಕ ಜ್ಞಾನಾಭಾವಾದೇವ ಮಿಥ್ಯಾಜ್ಞಾನಂ ಭವತಿ ಇತಿ ದರ್ಶಯಿತುಂ ಮಿಥ್ಯಾಜ್ಞಾನ ಸ್ವರೂಪಂ ಉಪದೇಷ್ಟುಮೇವ. ಅತ್ರ ಭಗವಂತಃ ಶಂಕರಾಚಾರ್ಯಾಃ ಅಧ್ಯಾಸ ಭಾಷ್ಯಂ ಲಿಖಿತವಂತಃ ಇತಿ ಶ್ರೀಚರಣಾಃ ವದಂತಿ. ಅನಂತರಂ ಅತ್ರ ವದಂತಿ ಶಂಕರಾಚಾರ್ಯಾಃ ತಮೇತಂ ಅವಿದ್ಯಾಖ್ಯಂ ಆತ್ಮನಾತ್ಮನೋಹಂ ಇತರೇತರಾಧ್ಯಾಸಂ ಪುರಸ್ಕೃತ್ಯ ಸರ್ವೇ ಪ್ರಮಾಣ ಪ್ರಮೇಯ ವ್ಯವಹಾರಾಃ ಲೌಕಿಕಾಃ ವೈದಿಕಾಶ್ಚ ಪ್ರವೃತ್ತಾಃ ಸರ್ವಾಣಿ ಚ ಶಾಸ್ತ್ರಾಣಿ ವಿಧಿ ಪ್ರತಿಷೇಧ ಮೋಕ್ಷ ಪರಾಣಿ ಇತಿ ಭಗವತಃ ಶಂಕರಸ್ಯ ವಾಕ್ಯಂ. ಸರ್ವೇ ವ್ಯವಹಾರಾಃ ಅಧ್ಯಾಸಂ ಪುರಸ್ಕೃತ್ಯ ಪ್ರವರ್ತಂತೆ ಇತಿ ಲಿಖಂತಿ ಶಂಕರಾಚಾರ್ಯ. ಅತ್ರ ಪರಮ ಪೂಜ್ಯಾಃ ಶ್ರೀಚರಣಾಃ ವದಂತಿ ಯಥಾ ಪ್ರಮಾತೃಣಾಂ ಪ್ರವೃತ್ತಯಃ ಯಥಾ ಚ ಪ್ರಮಾಣಾನಾಂ ಲೌಕಿಕಾನಾಂ ಪ್ರವೃತ್ತಯಃ ಏವಮೇವ ಶಾಸ್ತ್ರ ಪ್ರವೃತ್ತಯಃ ಅಪಿ ಅಧ್ಯಾಸ ಪೂರ್ವಕಾ ಏವ. ಬಾ ಅನೇನ ವಾಕ್ಯೇನ ಪಠಿತೇನ ಭಯಂ ಭವತಿ ಸರ್ವೇಷಾಂ ವಿಶೇಷತಃ ಮೀಮಾಂಸಕಾನಾಂ ಭಯಂ ಭವತಿ. ಅತ್ರ ಸದ್ಗುರವಃ ವದಂತಿ ಯಥಾ ಅಜ್ಞಾನೇನೈವ ಸಾಮಾನ್ಯ ಲೌಕಿಕಾಃ ಸರ್ವಂ ವ್ಯವಹಾರಂ ಕುರ್ವಂತಿ ಗೃಹ ನಿರ್ಮಾಣಂ ಕುರ್ವಂತಿ ಶಾಖಾದೀನ್ ಆನೀಯ ಪಕ್ತ್ವಾ ಅನಂತರಂ ಭೋಜನಂ ಕುರ್ವಂತಿ ವಸ್ತ್ರಂ ಧಾರಯಂತಿ ಸ್ನಾನಾದಿಕಂ ಲೌಕಿಕ ವ್ಯವಹಾರ ಏತೇ ಸರ್ವೇಪಿ ಲೌಕಿಕಾಃ ವ್ಯವಹಾರಃ ಅಧ್ಯಾಸ ಪುರಸ್ಸರಃ ಇತಿ. ಏವಮೇವ ಶಾಸ್ತ್ರೀಯ ವ್ಯವಹಾರಃ ಅಪಿ
अहम ब्राह्मण अहम वैदिक अहम सोमयाजी अहम अवधानी अहम इदानी सदाचार संपन्न इदानीम प्रत्यहम यज्ञयागादनुष्ठान करोमि इति यः मन्यते सोऽपि अज्ञानी एव। श्रीचरणानां व्याख्यानमेतत् यथा प्रमातॄणां प्रवृत्तयः अहं प्रमाता अहं ज्ञाता इति मत्वा यथा सर्वाः प्रवृत्तयः अध्यासं पुरस्कृत्य प्रवृत्ताः यथा च लौकिकानां प्रमाणानां प्रवृत्तयः इदं चक्षुः इदं श्रोत्रम् इदं मनः अनेन मनसा अहं सुखं दुःखं च अनुभवामि चक्षुषा पश्यामि इति कार्यकरणव्यापाराः सर्वे अपि अध्यासं पुरस्कृत्यैव। एवमेव सद्गुरुपुङ्गवाः श्रीचरणाः लिखन्ति शास्त्रप्रवृत्तयोपि अस्मिन् दिने एकादशी अस्मिन् दिने अमावास्या अस्मिन् दिने पूर्णिमा अस्मिन् दिने अष्टमी तिथिः अहं ब्राह्मणः अहं गृहस्थः मया सद्याज्यानुष्ठानं कर्तव्यम् इत्यादीनि लौकिकान्यपि सर्वाणि अध्यासं पुरस्कृत्यैव प्रवर्तन्ते इति श्रीचरणाः वदन्ति। न तु शास्त्राणां वेदवाक्यरूपाणाम् अपौरुषेयत्वादि हेतुविशेषात् अन्यादृशी प्रवृत्तिर्भवति इत्यभिप्रायः। सुन्दरवाक्यमेतत्। केचिज्जनाः मन्यन्ते लौकिकानां सामान्यप्राकृतानां जनानां व्यवहाराः अविद्यापुरस्तराः भवन्तु अपि तु वैदिकव्यवहाराः शास्त्रीयव्यवहाराः यज्ञयागादिव्यवहारः कथं वा भोः अध्यासपुरस्तराः भवितुमर्हन्ति? किं विशेषो नास्ति इति पृष्टे विशेषो नास्ति। यथा पश्वादीनां व्यवहाराः यथा लौकिकजनानां व्यवहाराः यथा संसारिणां व्यवहाराः अध्यासं पुरस्कृत्य प्रवृत्ताः तथैव शास्त्रोक्त श्रौतस्मार्तकर्मव्यवहाराः अपि अध्यासमेव पुरस्कृत्य प्रवृत्ताः इति श्रीचरणाः अस्यां सुगमाख्यायां व्याख्यायां लिखन्ति। न कोऽपि भेदः उभयोरपि व्यवहारयोः अध्यासपुरस्सरत्वं समानं नैव भेदः नैव विशेषः इति उदाहरणमिच्छामि। एकस्मिन् स्वप्ने एकस्य पुरुषस्य कोटिकोटिरूप्यकाणि प्राप्तानि तथा तेनैव पुरुषेण एकः प्राचीनः घटः प्राप्तः प्राचीनः घटः प्राप्तः प्राचीनस्य घटस्य पञ्चरूप्यकाणि भवन्ति प्राचीनस्य घटस्य रूप्यकद्वयं भवति कोटिकोटिरूप्यक सम्भावितं वस्तु सम्भावितानि वस्तूनि अनेक रत्नमाला अथवा वज्रहारः लब्धः। इदानीं स्वप्ने वज्रहारः श्रेष्ठः कोटिकोटिरूप्यमौल्यकः घटः अथवा घटः अल्पमौल्यकः। यदा स्वप्नात् उत्थितो भवति अनादिमायया सुप्तः यदा जीवः प्रबुध्यते अयम् अनिद्रमस्वप्नम् अद्वैतं बुध्यते तदा इति। यदा स्वप्नात् उत्थितः जाग्रति आगतः तदा मन्यते वज्रहारः घटः घटः सर्वेऽपि त्रयः पदार्थाः समानाः। सत्यं वा? तत्र स्वप्ने दृष्टं रत्नं स्वप्ने दृष्टं सौवर्णमाभरणं स्वप्ने दृष्टे दृष्टः घटः यथा सर्वमपि अनृतमेव सर्वमपि मिथ्याज्ञानकल्पितमेव सर्वमपि मनस्सङ्कल्पितमेव। एवमेव ब्रह्मज्ञानोदयानन्तरम् अविद्यायां निवृत्तायां सत्यां सर्वे व्यवहाराः निवर्तिता भवन्ति। यद्यपि ब्रह्मज्ञानी सर्वान् व्यवहारान्
ಕುರುವನ್ನಿವ ದೃಶ್ಯತೆ ತಥಾಪಿ ತೇಷು ವ್ಯವಹಾರೇಷು ಸತ್ಯ ಸತ್ಯತ್ವ ಬುದ್ಧಿ ನಾಸ್ತಿ ಇತಿ ವದಂತಿ. ಅಧ್ಯಾಸಕರ್ತ ಏವ ಪುರುಷ ಶ್ರೀಚರಣಾನ ವಾಕ್ಯಮೇತದ್ ಅಧ್ಯಾಸಕರ್ತ ಏವ ಪುರುಷ ಅಧಿಕ್ರಿಯತೆ ಶಾಸ್ತ್ರೋಕ್ತ ಸಾಧನೇಶು ಕಥಂ ವರ್ತತೆ ವಾಕ್ಯಂ ಶಾಸ್ತ್ರೋಕ್ತ ಸಾಧನೇಶು ಶಾಸ್ತ್ರೇಶು ಯಾನಿ ಯಾನಿ ಸಾಧನಾನಿ ವಿಹಿತಾನಿ ಸಂತಿ ಸಂಧ್ಯಾವಂದನಂ ಜಪಃ ದೇವಪೂಜಾ ಶ್ರದ್ಧ ಶ್ರಾದ್ದಕರಣಂ ತದ ಅತಿಥಿ ಸೇವಾ ಯಜ್ಞ ಯಾಗ ಹೋಮ ಹವನಂ ಇತ್ಯಾದೀನಿ ಸಾಧನ. ಏತಾನಿ ಸರ್ವಾಣಿ ಸಾಧನಾನಿ ಅಧ್ಯಾಸಕರ್ತ ಏವ ಪುರುಷ ಅಧಿಕ್ರಿಯತೆ. ಯಹ ಅಧ್ಯಾಸಕರ್ತ ಅಹಂ ಮನುಷ್ಯ ಅಹಂ ಗೃಹಸ್ಥ ಅಹಂ ಸ್ಮಾರ್ಥ ಅಹಂ ಬ್ರಾಹ್ಮಣ ಇದೆ ಯಹ ಮನ್ಯತೆ ಸಹ ಅಜ್ಞಾನೀ ಖಲು ಸಹ ಅವಿದ್ಯಾವಾನ್ ಖಲು ಕುತಃ ಸಹ ಪರಮಾರ್ಥತಃ ಬ್ರಹ್ಮಸ್ವರೂಪ ಏವ ಉಪನಿಷತ್ತು ಉದ್ಘೋಷಯತಿ ಐತದಾತ್ಮಮಿದಂ ಸರ್ವಂ ತತ್ ಸತ್ಯಂ ಸ ಆತ್ಮ ತತ್ವಮಸಿ ಶ್ವೇತಕೇತೋ ಇತಿ. ಯದಾ ಆತ್ಮಾನಂ ಸತ್ಸ್ವರೂಪಂ ಆತ್ಮಾನಂ ಸಚ್ಚಿದಾನಂದ ಸ್ವರೂಪಂ ನ ಜಾನಾತಿ ಸಹ ಅಜ್ಞಃ. ಅಜ್ಞಸ್ಯ ಅವಶ್ಯಮೇವ ಸರ್ವೇ ವ್ಯವಹಾರಾಃ ಸತ್ಯತ್ವೇನ ಪ್ರತಿಭಾಸಂತೆ ಅಪಿತು ಸಹ ವ್ಯವಹಾರಃ ಅಧ್ಯಾಸ ಪುರಸ್ಸರ ಏವ. ಅಧ್ಯಾಸಂ ಸಮಾಶ್ರಿತ್ಯೈವ ಸುಗಮ ವಾಕ್ಯಮೇತತ್. ಅಧ್ಯಾಸಂ ಸಮಾಶ್ರಿತ್ಯೈವ ಚ ಸಾಧ್ಯ ಸಾಧನ ಬಂಧ ಮೋಕ್ಷ ಆದಿ ಪದಾರ್ಥಾನ್ ಪ್ರತಿಪಾದಯಂತಿ ಶಾಸ್ತ್ರಾಣಿ ಶ್ರೀಚರಣಾನ ವಾಕ್ಯಮೇತದ. ಸಾಧ್ಯ ಸಾಧನ ಸಂಬಂಧ ಬ್ರಹ್ಮಜ್ಞಾನಂ ಸಾಧನಂ ಮೋಕ್ಷ ಸಾಧ್ಯ ಬಂಧ ಮೋಕ್ಷ ಇದಾನಿ ಅಹಂ ಬದ್ಧ ಅಸ್ಮಿ ಬಂಧ ಅಸ್ತಿ ಬಂಧ ಅಪನೇತವ್ಯ ಬಂಧ ಅಪನಯನಾನಂತರಂ ಮೋಕ್ಷ ಲಭ್ಯತೆ ಮೋಕ್ಷ ಮಯಾ ಪ್ರಾಪ್ಯ ಇತ್ಯಾದಿ ವ್ಯವಹಾರ ಅಪಿ ಅಧ್ಯಾಸಂ ಸಮಾಶ್ರಿತ್ಯೈವ ಪ್ರವೃತ್ತಂ ಪ್ರವೃತ್ತಃ ಶಾಸ್ತ್ರಾನಿ ಪ್ರವೃತ್ತಂ ನತು ವಸ್ತು ಸಂತ ಏವ ಪದಾರ್ಥ. ರಾಮ ರಾಮ ವಸ್ತು ಸಂತ ವಸ್ತು ಸನ್ ವಸ್ತು ಸಂತ ವಸ್ತು ಸಂತ ಏತೆ ಪದಾರ್ಥ ಪರಮಾರ್ಥತಃ ಸಂತಿವ ಪರಮಾರ್ಥತಃ ಬಂಧ ಅಸ್ತಿವ ಪರಮಾರ್ಥತಃ ಅವಿದ್ಯಾ ಅಸ್ತಿವ ಪರಮಾರ್ಥತಃ ಗುರು ಅಸ್ತಿವ ಪರಮಾರ್ಥತಃ ಶಿಷ್ಯ ಇತ್ಯಸ್ತಿವ ನೈವ ಸರ್ವಂ ಬ್ರಹ್ಮೈವ. ಯದಾ ಸರ್ವಂ ಬ್ರಹ್ಮೈವ ಇತಿ ನ ಜಾನಾತಿ ತತ್ರೈವ ಅವಿದ್ಯಾ ವರ್ತತೆ ಅತಃ ಅವಿದ್ಯಾ ಏವ ಸರ್ವೇ ವ್ಯವಹಾರಃ ಲೌಕಿಕಾಃ ವ್ಯವಹಾರಃ ಅಧ್ಯಾಸಂ ಪುರಸ್ಕೃತ್ಯ ಪ್ರವರ್ತಂತೆ ವೈದಿಕಾಃ ವ್ಯವಹಾರಃ ಅಧ್ಯಾಸಂ ಪುರಸ್ಕೃತ್ಯೈವ ಪ್ರವೃತ್ತಃ ತಥೈವ ವೇದಾಂತ ವ್ಯವಹಾರಃ ಅಪಿ ಅಧ್ಯಾಸಂ ಪುರಸ್ಕೃತ್ಯೈವ ಪ್ರವೃತ್ತಃ ಇತಿ ವದಂತಿ. ಕುತ ಇತಿ ಚೇತೆ ಉಕ್ತಂ ಹಿ ಅಭಿಯುಕ್ತೈ ಗೌಡಪಾದಾಚಾರ್ಯೈ. ತರ್ಹಿ ಪರಮಾರ್ಥಃ ಕಃ ಇತಿ ಪೃಷ್ಟೆ ನ ನಿರೋಧೋ ನ ಚೋತ್ಪತ್ತಿಃ ನ ಬದ್ಧೋ ನ ಚ ಸಾಧಕಃ ನ ಮುಮುಕ್ಷುರ್ನ ವೈ ಮುಕ್ತಃ ಇತ್ಯೇಷ ಪರಮಾರ್ಥತಃ. ಕಾ ಪರಮಾರ್ಥತಃ ಪರಮಾರ್ಥ ಸ್ವರೂಪಂ ಕಿಂ ನಿಜ ಸ್ವರೂಪಂ ಕಿಂ ಇತಿ ಪೃಷ್ಟೆ ಸರ್ವಂ ಬ್ರಹ್ಮೈವ ಪುರುಷ ಏವೇದಂ ವಿಶ್ವಂ ತಪೋ ಕರ್ಮ ಸರ್ವಾವೃತಂ ಏತದ್ಯೋ ವೇತನ್ ಏತಂಗುಹಾಯಂ ಸ್ವವಿದ್ಯಾ ಗ್ರಂಥಂ ವಿಕಿರ ಸರ್ವಂ ಆತ್ಮಸ್ವರೂಪಂ ಸರ್ವಂ ಬ್ರಹ್ಮಸ್ವರೂಪಮೇವ ಇತಿ ಯದಾ ಜಾನಾತಿ ತದಾ ಅಜ್ಞಾನಂ ನಿವರ್ತತೆ. ಅಜ್ಞಾನಂ ನಾಮ ಕಿಂ ಬ್ರಹ್ಮಜ್ಞಾನೇನ ನಿರಸ್ಯಮಾನಂ ಅಜ್ಞಾನಂ ಕಿಮಿತಿ ಪೃಷ್ಟೆ ತತ್ ದರ್ಶಯಿತುಮೇವ ಅಧ್ಯಾಸ ಭಾಷ್ಯಂ ಭಗವತಾ ಶಂಕರೇಣ ಲಿಖಿತಮಸ್ತಿ. ಅನಂತರಂ ಶ್ರೀಚರಣಾ ವದಂತಿ ಸರ್ವಲೋಕ ಪ್ರತ್ಯಕ್ಷ ಇತಿ ಅಧ್ಯಾಸಸ್ಯ ಸರ್ವಾನುಭವ ಸಿದ್ಧತ್ವ ತತ್ರ ಪ್ರಮಾಣಾನ್ವೇಷಣ ವ್ಯರ್ಥ ಪ್ರಯಾಸ.
ಅಧ್ಯಾಸ ಸ್ವರೂಪೇ ಪ್ರಮಾಣಾನಿ ನಾಪೇಕ್ಷ್ಯಂತೆ. ಅಧ್ಯಾಸ ಅಸ್ತಿ ಇತ್ಯತ್ರ ಕಿಂ ಪ್ರಮಾಣಂ ಕಿಂ ಪ್ರತ್ಯಕ್ಷಂ ಅಥವಾ ಅನುಮಾನಂ ಅಥವಾ ಶಾಸ್ತ್ರಮಿತಿ ನ ಪ್ರಷ್ಟವ್ಯಂ. ಕುತಃ ಅಧ್ಯಾಸೇನೈವ ಸರ್ವೇಷಾಂ ಪ್ರಮಾಣಾನಾಂ ಅಸ್ತಿತ್ವಂ. ಯಾವತ್ ಪರ್ಯಂತಂ ಅವಿದ್ಯಾ ವಿದ್ಯತೆ ಯಾವತ್ ಪರ್ಯಂತಂ ಅಧ್ಯಾಸ ಅಸ್ತಿ ತಾವತ್ ಪರ್ಯಂತಮಪಿ ಪ್ರಮಾತ ಪ್ರಮಾಣ ಪ್ರಮೇಯ ವ್ಯವಹಾರ ಸಂಭವಂತಿ. ಸಚ ಅಧ್ಯಾಸಂ ವಿನಾ ನೋಪಪದ್ಯತೆ ಇತಿ ದರ್ಶಿತಂ. ಅತಏವ ಏತಾದೃಶಂ ಅಧ್ಯಾಸಂ ದೂರೀಕರ್ತುಮೇವ ಬ್ರಹ್ಮಜ್ಞಾನಂ ಪ್ರಾಪ್ತವ್ಯಂ. ಭವತು ಕಥಂ ಬ್ರಹ್ಮಜ್ಞಾನಂ ಪ್ರಾಪ್ತವ್ಯಮಿತಿ ಪೃಚ್ಛೆ. ಅತ್ರ ಭಗವಾನ್ ಶಂಕರಃ ವದತಿ ಏವ ಮಯ ಮನಾದಿರನಂತಃ ನೈಸರ್ಗಿಕೋಧ್ಯಾಸಃ ಮಿಥ್ಯಾ ಪ್ರತ್ಯಯ ರೂಪ ಕರ್ತೃತ್ವ ಭೋಕ್ತೃತ್ವ ಪ್ರವರ್ತಕ ಇತ್ಯುಕ್ತ್ವಾ ಅಸ್ಯಾನರ್ಥ ಹೇತೋ ಪ್ರಹಾಣಾಯ ಆತ್ಮೈಕತ್ವ ವಿದ್ಯಾ ಪ್ರತಿಪತ್ತಯೇ ಸರ್ವೇ ವೇದಾಂತಾಃ ಆರಭ್ಯಂತೆ. ಸರ್ವೇಷಾಂ ವೇದಾಂತಾನಾಂ ಪ್ರವೃತ್ತೌ ಕೋ ವಾ ಹೇತು ಇತಿ ಪೃಷ್ಟೆ. ಬ್ರಹ್ಮಜ್ಞಾನಮುಪದಿಶ್ಯ ಬ್ರಹ್ಮವಿದ್ಯೋಪದೇಶ ಪೂರ್ವಕಂ ಸರ್ವ ಅನರ್ಥ ಹೇತುಭೂತ ಅಧ್ಯಾಸಸ್ಯ ನಿವೃತ್ತ್ಯರ್ಥಮೇವ ಸರ್ವೇಷಾಂ ವೇದಾಂತಾನಾಂ ಪ್ರವೃತ್ತಿ ಇತಿ ವದಂತಿ. ಅತ್ರ ಗುರುಣಾ ವಾಕ್ಯಮೇವ ಪಠಾಮಿ. ತದೇವಂ ಸರ್ವೇಪಿ ವೇದಾಂತಾಃ ಈಶಾ ಕೇನ ಕಥಾ ಪ್ರಶ್ನ ಮುಂಡಕ ಮಾಂಡೂಕ್ಯ ಐತ್ರೇಯ ತೈತ್ರೇಯ ಛಾಂದೋಜ್ಯ ಬೃಹದಾರಣ್ಯಕಾದಯ ಸರ್ವೇಪಿ ವೇದಾಂತಾಃ ಆತ್ಮೈಕತ್ವ ವಿದ್ಯಾ ಪ್ರತಿಪತ್ತಯೇ ಆರಭ್ಯಂತೆ. ಶ್ರೀಚರಣಾನಾಂ ಸದ್ಗುರುಣಾಂ ವಾಕ್ಯಮೇತದ್. ವಿದ್ಯಾಯಾಶ್ಚ ಫಲಂ ಯದಾ ಬ್ರಹ್ಮವಿದ್ಯಾ ಪ್ರಾಪ್ಯತೆ ಕಿಂ ಪ್ರಯೋಜನಂ. ಬ್ರಹ್ಮವಿದ್ಯಾಯಾಂ ಆತ್ಮವಿದ್ಯಾಯಾಂ ಪ್ರಾಪ್ತಾಯಾಂ ಸತ್ಯಂ ಕಿಂ ಫಲಮಿತಿ ಪೃಷ್ಟೆ. ಸಂಸಾರ ಅನರ್ಥ ಹೇತೋ ಅವಿದ್ಯಾಯಾಃ ಪ್ರಹಾಣಂ. ಸಂಸಾರಸ್ಯ ದುಃಖಸ್ಯ ಅನರ್ಥ ರೂಪಸ್ಯ ಪ್ರಹಾಣಮೇವ ಅವಿದ್ಯಾಯಾಃ ಪ್ರಹಾಣಮೇವ ಫಲಂ. ಯದಾ ಸಾಧನ ಚತುಷ್ಟಯ ಸಂಪನ್ನೇನ ಮುಮುಕ್ಷುಣ ಸದ್ಗುರು ಸನ್ನಿಧೌ ವೇದಾಂತೋಪದೇಶಾಃ ಸಮ್ಯಕ್ ಶ್ರೂಯಂತೆ. ವೇದಾಂತೋಪದೇಶ ಶ್ರವಣಾನಂತರಂ ಸಹ ಮನನಂ ನಿಧಿಧ್ಯಾಸನಂತ ಕರೋತಿ ತಸ್ಯ ಮನಸಿ ಆತ್ಮಜ್ಞಾನೋದಯಃ ಭವತಿ. ಆತ್ಮಜ್ಞಾನೋದಯೇ ಸತಿ ಆತ್ಮಜ್ಞಾನಸ್ಯ ವಿರುದ್ಧಭೂತ ಅವಿದ್ಯಾ ಸ್ವಯಮೇವ ನಿವರ್ತತಿ. ಯದ ಅವಿದ್ಯಾ ನಿವೃತ್ತಾ ಭವತಿ ಸಹ ಕೃತಕೃತ್ಯೋ ಭವತಿ. ಅವಿದ್ಯಾಯಾಂ ನಿವೃತ್ತಾಯಾಂ ಸತ್ಯಾಂ ಸಹ ಮುಕ್ತೋ ಭವತಿ ಇತ್ಯುದ್ದೇಶೇನ ಅತ್ರ ಭಗವಾನ್ ಶಂಕರಃ ಪ್ರಾರಂಭೆ ಅಧ್ಯಾಸ ಭಾಷ್ಯಂ ಲಿಖಿತವಾನ್ ಅಸ್ತಿ. ತದೇತು ಉಭಯಮತ್ರ ಶಾರೀರಿಕ ಮೀಮಾಂಸಾಯಾಂ ನ್ಯಾಯತಃ ನಿರ್ಣೇಷ್ಯತೆ ಇತಿ ಸೂಚಿತಂ. ಅತ್ರ ಚ ವಿದ್ಯಯಾ ಪ್ರಹಾತವ್ಯತ್ವೇನ ಸೂತ್ರಿತಾಯಾ ಇಯಂ ಅವಿದ್ಯಾ. ವಿದ್ಯಯಾ ಬ್ರಹ್ಮವಿದ್ಯಯಾ ಪ್ರಹಾತವ್ಯತ್ವೇನ ನಾಶಯಿತವ್ಯತ್ವೇನ ಸೂತ್ರಿತ ಸೂಚಿತ ಯಾ ಅವಿದ್ಯಾ ವಿದ್ಯತೆ ಸಾ ಸತ್ಯಾಂತತಯೋಃ ಆತ್ಮನಾತ್ಮನೋಃ ಅನ್ಯೋನ್ಯ ಅಧ್ಯಾಸ ರೂಪಾ ಏವ. ವಿದ್ಯಾ ಚ ಆತ್ಮನಃ ಅದ್ವಿತೀಯ ಬ್ರಹ್ಮ ಸ್ವರೂಪೇಣ ನಿರ್ಧಾರಣಮೇವ. ವಿದ್ಯಾ ನಾಮ ಆತ್ಮನಃ ಸ್ವರೂಪ ನಿರ್ಧಾರಣಂ. ಅವಿದ್ಯಾ ನಾಮ ಆತ್ಮನಾತ್ಮನೋಃ ಅವಿವೇಕೇನ ಅನ್ಯಥಾ ಗ್ರಹಣಮೇವ ಇತಿ ದರ್ಶಯಿತ್ವಾ ಇತಿ ವಿಷಯದಯಿತುಮೇವ ವಿಷದಯಿತುಂ ಸ್ಪಷ್ಟೀಕರ್ತುಮೇವ ಭಗವತಃ ಶಂಕರಸ್ಯ ಭಾಷ್ಯ ಸಂದರ್ಭಃ. ಸಮೀಚೀನಂ ವಾಕ್ಯಂ. ಕಿಮರ್ಥಂ ಭಗವಾನ್ ಶಂಕರಃ ಪ್ರಾರಂಭೇ ಪೀಠಿಕಾಯಾಂ ಅಧ್ಯಾಸ ಭಾಷ್ಯಂ ಲಿಖಿತವಾನ್ ಇತಿ ಪೃಷ್ಟೆ. ಇದಮೇವ ಉತ್ತರಂ. ಸಕಲ ಶಾಸ್ತ್ರೋಪೋದ್ಘಾತ ರೂಪಃ ಇದಂ ಅಧ್ಯಾಸ ಭಾಷ್ಯಂ ನ ಕೇವಲಂ ಬ್ರಹ್ಮಸೂತ್ರ ಭಾಷ್ಯಸ್ಯ ಉಪೋದ್ಘಾತ ರೂಪಂ ಕಿಂತು
ಸಕಲ ಶಾಸ್ತ್ರೋಪೋದ್ಘಾತ ರೂಪ ಅಸ್ಯಾಂ ಪೃಥಿವ್ಯಾಂ ಯಾವಂತೆ ಶಾಸ್ತ್ರಾಣಿ ವಿದ್ಯಂತೆ ಸರ್ವಾಣಿ ಶಾಸ್ತ್ರಾಣಿ ಅವಿದ್ಯಾಂ ಪುರಸ್ಕೃತ್ಯೇವ ಪ್ರವೃತ್ತಾನಿ. ಅವಿದ್ಯಾಯಾಂ ನಿವೃತ್ತಾಯಾಂ ಸತ್ಯಾಂ ಪರಸ್ಮಿನ್ ಬ್ರಹ್ಮಣಿ ಸಚ್ಚಿದಾನಂದ ಸ್ವರೂಪೇ ಅದ್ವಿತೀಯ ಸ್ವರೂಪೇ ಜಾತೆ ಸತಿ ನೈವ ವ್ಯವಹಾರ ನೈವ ಶಾಸ್ತ್ರಂಚ ಸರ್ವಂ ಬ್ರಹ್ಮೇವ ಭವತಿ. ತಥಾಚ ವ್ಯಾಖ್ಯಾತಂ ಅಸ್ಮಾಭಿಃ ಇತಿ ಸರ್ವಂ ಶಿವಂ. ಅಸ್ಮಾಭಿಃ ಸಚ್ಚಿದಾನಂದೇಂದ್ರ ಸರಸ್ವತಿ ಶ್ರೀಚರಣೈಃ ಉಚ್ಯತೆ. ಅಸ್ಮಾಭಿಃ ಅಧ್ಯಾಸ ಭಾಷ್ಯಂ ಯಥಾಶಕ್ತಿ ಸಮ್ಯಕ್ ವ್ಯಾಖ್ಯಾತಮಸ್ತಿ. ಯದಿ ಮುಮುಕ್ಷವಃ ಸಾಧಕಃ ಪರಮಾರ್ಥತಃ ತತ್ವ ಜಿಜ್ಞಾಸವಃ ಪರಮಾರ್ಥತಃ ತತ್ವ ಜಿಜ್ಞಾಸವಃ ಏತಾಂ ಸದ್ಗುರು ಚರಣೈಃ ರಚಿತಾಂ ಸುಗಮಾಂ ವ್ಯಾಖ್ಯಾಂ ಸಮ್ಯಕ್ ಅಧ್ಯಯನಂ ಕುರ್ವಂತಿ ಅವಶ್ಯಮೇವ ತೇಷಾಂ ಮನಸಿ ಬ್ರಹ್ಮಜ್ಞಾನೋದಯಃ ಭವತಿ. ಬ್ರಹ್ಮಜ್ಞಾನೇ ಉದಿತೇ ಸತಿ ತೇ ಕೃತಾರ್ಥಾಃ ಭವಂತಿ ಅಜ್ಞಾನಂ ಸಂಪೂರ್ಣತಯಾ ಬಾಧಿತಂ ಭವತಿ ಇತ್ಯುಕ್ತ್ವಾ ಅಸ್ಯ ಉಪನ್ಯಾಸಸ್ಯ ಸಮಾಪ್ತಿಂ ಕರ್ತುಂ ಇಚ್ಛಾಮಿ. ಶ್ರೀಚರಣೈಃ ಸದ್ಗುರುಪಾದೈಃ ಪ್ರಾರಂಭೇ ಶ್ಲೋಕ ಚತುಷ್ಟಯಂ ಯಜಿತಮಸ್ತಿ. ಏಕಂ ಶ್ಲೋಕಂ ಪಠಾಮಿ. ಭಾಷ್ಯಂ ಯದ್ಯಪಿ ಪೂರ್ಣಮೇವ ಬಹುಭಿಃ ವ್ಯಾಖ್ಯಾತ ಪೂರ್ವಂ ಬುಧೈಃ ಅಸ್ಮ್ಯಂಸ್ತೇಪಿ ತಥಾಪಿ ಮೋಹಮಗಮನ್ ಯದ್ವಾದಿ ವೈ ಮತ್ಯತಃ ಅಧ್ಯಾಸೈಕ ನಿರೂಪಣೇನ ನಿಖಿಲಂ ಭಾಷ್ಯಾರ್ಥಮಾತನ್ವತಿ ಸ್ವಾತ್ಮಾನಂದ ವಿಧಾಯಿನೀ ಚ ಸುಗಮ ವ್ಯಾಖ್ಯಾನಕೇಶಾಂ ಮುದೇ ಇತಿ ಪ್ರಾರಂಭೆ. ಅಂತೆ ಚ ಶ್ರೀಚರಣೈಃ ಚತ್ವಾರಃ ಶ್ಲೋಕಃ ರಚಿತಾಃ ಸಂತಿ. ಏಕಂ ಶ್ಲೋಕಂ ಪಠಾಮಿ. ಏಕಂ ತತ್ವಂ ಯತಿಹ ಸಕಲಂ ದೃಶ್ಯತೆ ಶೂಯತೆ ವಾ ಸತ್ಯಂ ಸತ್ಯಂ ತಮಸಿ ತದಿತಿ ಶಾವಯದ್ವೇದ ವಾಕ್ಯಂ ಭಾಷ್ಯ ವ್ಯಾಖ್ಯಾಂ ವಿಮೃಶ ಸುಗಮಾಮ್ಯೇತದರ್ಥಾವಗತ್ಯೈ ಮೂಲಾ ವಿದ್ಯಾಂ ಜಯಿಹಿ ವಿತತಾಂ ಸಚ್ಚಿದಾನಂದ ದೃಷ್ಟ್ಯಾ ಇತಿ ಶ್ರೀಮತ್ ಪೂಜ್ಯಪಾದ ಶಂಕರ ಭಗವಚ್ಚರಣ ನಿರಂತರ ಸ್ಮರಣ ಪರಿಚಯಾವಾಪ್ತ ವೇದಾಂತ ಪ್ರವೇಶೇನ ಶ್ರೀ ಶ್ರೀ ಸಚ್ಚಿದಾನಂದೇಂದ್ರ ಸರಸ್ವತಿ ಭಿಕ್ಷುಣ ನಿರ್ಮಿತ ಸುಗಮಾಖ್ಯ ವ್ಯಾಖ್ಯ ಸಮಾಪ್ತಿ ಮಗಮತಿ. ಓಂ ತತ್ಸತಿ ಬ್ರಹ್ಮನಿಷ್ಠಾಯ ವಿದ್ಮಹೇ ಸಂಯಮೀಂದ್ರಾಯ ಧೀಮಹಿ ತನ್ನ ಸಚ್ಚಿದಾನಂದ ಪ್ರಚೋದಯಾತ್. ನಮೋ ನಮಃ ಸದ್ಗುರು ಪಾದುಕಾಭ್ಯಾಂ ಶ್ರೀ ಶ್ರೀ ಸಚ್ಚಿದಾನಂದೇಂದ್ರ ಸರಸ್ವತಿ ಸದ್ಗುರು ಪ್ರಸಾದೇನ ಜ್ಞಾನ ಭಕ್ತಿ ವೈರಾಗ್ಯ ಸಿದ್ಧಿರಸ್ತು. ಅಧ್ಯಾಸ ಭಾಷ್ಯಾರ್ಥ ಅವಬೋಧ ಭವತು. ಓಂ ಶಾಂತಿ ಶಾಂತಿ ಶಾಂತಿ.